इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। गुजरातस्य गांधी नगरे महात्मा मंदिरे 10मं जीवत् गुजरात वैश्विक शिखर सम्मेलनम् अद्य प्रारब्धम्। पूर्व राष्ट्रपतिः रामनाथ कोविंदः मिथ्या भ्रामक वार्ता समस्यायाः विषये गभीरां चिन्तां व्यक्तीकृतवान्। भारतेन उक्तं यत् एतत् इजराइल फिलिस्तीन देशयोः नेतारैः सह नित्यं सम्पर्के अस्ति। हिंदी भाषायाः प्रचारार्थम् अद्य विश्व हिंदी दिवसः आचर्यते। श्रीलंका देशस्य कैंडी नगरे IIT मद्रासस्य नूतन परिसरः उद्घाटयिष्यते। पूर्व प्रधानमन्त्री त्शेरिंग टोब्गे इत्यस्य पीपल्स डेमोक्रेटिक पार्टी PDP इति भूटानस्य संसदीय निर्वाचनेषु बहुमतं प्राप्य नूतनं सर्वकारं निर्मास्यति। अपि च बैडमिंटन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः क्वालालम्पुर नगरे मलेशिया ओपन क्रीडायाः द्वितीय परिक्रमे प्रविष्टवान्। अथ वार्ताः विस्तरेण। अद्य गुजरातस्य गांधी नगरे महात्मा मंदिरे 10मं जीवत् गुजरात वैश्विक शिखर सम्मेलनं प्रारब्धम्। प्रधानमंत्री नरेंद्र मोदी, संयुक्त अरब अमीरातस्य राष्ट्रपतिः मोहम्मद बिन जायदः अल नह्यानः, मोजाम्बिकस्य राष्ट्रपतिः फिलिप न्यूसी, तिमोर लेस्तस्य राष्ट्रपतिः खोसे रामोस होर्ता, चेक गणराज्यस्य प्रधानमंत्री पेत्र फियाला, केंद्रीय मंत्री पीयूष गोयलः तथा च गुजरातस्य मुख्यमंत्री भूपेन्द्र पटेलः उद्घाटनसत्रे सम्मिलिताः आसन्। सम्मेलनं सम्बोधयन् श्री भूपेन्द्र पटेलः उक्तवान् यत् 47 वर्षपर्यन्तं विकसित भारतस्य लक्ष्यं प्राप्तुं गुजरात प्रदेशः प्रमुखो भविष्यति। अस्मिन् सम्मेलने अमृतकालस्य रूपरेखायाः निर्णयः भविष्यति इति तेन उक्तम्। अस्मिन् अवसरे माइक्रॉन, रिलायंस, टाटा समूह इत्यादीनां प्रमुखाः वैश्विक भारतीय उद्योगाः गुजरात प्रदेशे स्वव्यापाराणां विस्तारस्य योजनां घोषितवन्तः। सुजुकी मोटर कॉर्पोरेशन, रिलायंस इंडस्ट्रीज, अडानी समूहः, आर्सेलर मित्तल इति च हरित विकास क्षेत्रे निवेशस्य विषये चर्चां कृतवन्तः। अदानी समूहेन आगामी 5 वर्षैः गुजराते 2 लाख कोटि रूप्यकाणां निवेशस्य घोषणा कृता। तथा च सुजुकी मोटर्स, आर्सेलर मित्तल इत्येतौ समूहौ नूतनानां संयंत्राणां स्थापनायाः घोषणां कृतवन्तौ। रिलायंस इंडस्ट्रीज इत्यस्य मुकेश अंबानी इत्यनेन गुजरातस्य हाजीरा नगरे देशस्य प्रथमं कार्बन फाइबर केन्द्रस्य स्थापनायाः घोषणा कृता। माइक्रॉन संघस्य मुख्य कार्यकारी संजय मेहरोत्रा इत्यनेन उक्तं यत् गुजरात प्रदेशे अर्धचालक निर्माणे माइक्रॉन संस्थायाः महत्वपूर्णा भूमिका भविष्यति। पूर्व राष्ट्रपतिः रामनाथ कोविंदः मिथ्या भ्रामक वार्ता समस्यायाः विषये गभीरां चिन्तां व्यक्तीकृतवान्। सः अवदत् यत् नूतन प्रौद्योगिक्याः कारणेन उत्पद्यमानानाम् आह्वानानां निवारणाय अस्माभिः सज्जैर्भाव्यम्। अद्य नवदिल्ली नगरे भारतीय जनसञ्चार संस्थानस्य IIMC इत्यस्य 55तमं दीक्षान्त समारोहं सम्बोधयन् श्री कोविंदः अवदत् यत् मिथ्या भ्रम वार्तानां समाजे प्रतिकूल प्रभावः भवति। तत्रैव विश्वसनीय सूचनाः प्रदातुं पत्रकाराणां प्रमुखं दायित्वमस्ति। उच्चतर TRP इति प्राप्त्यर्थं वार्ता प्रदानस्य उल्लेखं कुर्वन् श्री कोविंदः अवदत् यत् पत्रकारितायाः मूल्यानि सदैव निर्वाहितव्यानि भविष्यन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालीय पटले www.newsonair.gov.in इत्यत्र तथा च न्यूज ऑन AIR चलदूरभाषीय तन्त्रांचे उपलब्धो भविष्यति। भारतेन उक्तं यत् इजराइल फिलिस्तीन देशयोः नेतृभिः सह भारतं निरन्तरं सम्पर्के अस्ति।
मध्य एशिया देशेषु शीघ्रमेव शान्तिं पुनः स्थापयितुं मानवीय सहायतां सुनिश्चित्य च द्वन्द्वस्य निवारणस्य पक्षे भारतं सदैव वर्तते। संयुक्तराष्ट्र संघस्य भारतस्य स्थायी प्रतिनिधि रुचिरा कम्बोजः संयुक्तराष्ट्र संघस्य महासभायाम् अवदत् यत् इस्राएल हमासयोर्मध्ये प्रचलता संघर्षेण प्राणानां सम्पदां च महतिः हानिः जायते, मानवीय संकटश्च सृज्यते। सः भारतस्य शीघ्रतमां स्थितिं सामान्यां कर्तुं गाजायाः मानवीय सहायतां प्रदातुं च प्रयत्नानाम् उल्लेखं कृतवती। आतंकवादं विरुध्य शून्य सहिष्णुतायाः नीतिः भारतेन सर्वदा दृढतया परिपाल्यते इति तया उक्तम्। अद्य विश्व हिंदी दिवसः अस्ति। हिंदी भाषायाः प्रचारार्थं प्रतिवर्षम् अयं दिवसः आचर्यते। षडुत्तर 2000 वर्षे नागपुरे प्रथम विश्व हिंदी दिवस सम्मेलनस्य आयोजनं जातमासीत्। ततः परं प्रतिवर्षं जनवरी मासस्य 10 दिनाङ्के विश्व हिंदी दिवसः आचर्यते। विदेश मन्त्रालयः विदेशेषु च भारतीय दूतावासाः अपि प्रतिवर्षं हिंदी दिवसस्य आयोजनं कुर्वन्ति। श्रीलंका देशस्य शिक्षा मन्त्री डॉक्टर सुशील प्रेमजयन्ता अवदत् यत् श्रीलंका देशस्य कैंडी नगरे IIT मद्रासस्य नूतन परिसरस्य आरम्भः भविष्यति इति। प्रसारभारत्याः वार्ताहरेण सह संवादे तेनोक्तं यत् श्रीलंका राष्ट्रपतिना रणिल विक्रमसिंघेन वित्तमन्त्रित्वेन प्रस्तुते ऐषमः आयव्यय विवरणपत्रके एषः प्रस्तावः समाविष्टः। सः अवदत् यत् गतमासे भारत भ्रमणकाले सः IIT मद्रासस्य संकाय निदेशकैः सह चर्चां कृतवान्। डॉक्टर प्रेमजयन्ता अवदत् यत् परिसरस्य आरम्भार्थं IIT दलस्य श्रीलंका देशम् आगमनात् पूर्वं तस्य मन्त्रालयः IIT मद्रास नगरं प्रति शिक्षाविदां दलं प्रेषयिष्यति। पूर्व प्रधानमन्त्री त्शेरिंग टोब्गे इत्यस्य पीपुल्स डेमोक्रेटिक पार्टी PDP इति भूटानस्य संसदीय निर्वाचनेषु बहुमतं प्राप्य नूतनं सर्वकारं निर्मास्यति। भूटान प्रसारण सेवायाः सूचना अस्ति यत् PDP पक्षेण राष्ट्रिय सभायाः 30 आसनानि जित्वा सत्ता पुनः प्राप्ता। 58 वर्षीयः टोब्गे द्वितीयवारं प्रधानमन्त्री भविष्यति इति अपेक्षा अस्ति। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना भूटान देशे संसदीय निर्वाचनेषु शेरिंग टोब्गे पीपल्स डेमोक्रेटिक इत्येतयोः विजयानन्तरं वर्धापनानि प्रदत्तानि। अधुना क्रीडावार्ताः। बैडमिंटन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः कुआलालम्पुर नगरे मलेशिया ओपन क्रीडायाः द्वितीय परिक्रमे प्रविष्टवान्। सः ह्यः उद्घाटन परिक्रमे विश्वस्य 5म क्रमाङ्कस्य इंडोनेशिया देशस्य जोनाटन क्रिस्टी इत्येतं पराजितवान्। श्रीकान्तः अग्रे प्रागुपान्तीय चक्रीय क्रीडायां पूर्व विश्वस्य प्रथम क्रमाङ्कस्य हांगकांग नगरस्य NG कालांगएंग्स क्लब इत्येतं विरुध्य क्रीडिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। गुजरातस्य गान्धीनगरे महात्मा मन्दिरे 10मं जीवत् गुजरात वैश्विक शिखर सम्मेलनम् अद्य प्रारब्धम्। पूर्व राष्ट्रपतिः श्रीरामनाथ कोविन्दः मिथ्याभ्रामक वार्ता समस्यायाः विषये गभीरां चिन्तां व्यक्तीकृतवान्। भारतेन उक्तं यत् एतत् इस्राएल फिलिस्तीन देशयोः नेतृभिः सह नित्यं सम्पर्के अस्ति। हिंदी भाषायाः प्रचारार्थम् अद्य विश्व हिंदी दिवसः आचर्यते। श्रीलंका देशस्य कैंडी नगरे IIT मद्रासस्य नूतन परिसरः उद्घाटयिष्यते। पूर्व प्रधानमन्त्री त्शेरिंग टोब्गे इत्यस्य पीपुल्स डेमोक्रेटिक पार्टी PDP इति भूटानस्य संसदीय निर्वाचनेषु बहुमतं प्राप्य नूतनं सर्वकारं निर्मास्यति। अपि च बैडमिंटन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः द्वितीयक्रमे प्रविष्टवान् इति वार्ताः।